सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। शत्रुणापि प्रशंसितः लाचितः। पूर्वं स्वर्गदेवः चक्रधरसिंहः असमराज्यं परिपालयति स्म। तस्य सेनानायकः लाचित् वरफुकनः इति राज्ञा दत्तः बिरुदः। लाचितस्य पिता अपि राजास्थाने उद्योगी आसीत्। अतः आबाल्यात् एव लाचितः क्षत्रियोचितासु विद्यासु अनितरसाधारणं नैपुण्यं प्राप्तवान् आसीत्। अतः एव अल्पे एव वयसि सः सेनानायकदं प्राप्य शौर्यादिकं प्रदर्श्य वरफुकनः इति बिरुदमपि प्राप्तवान् आसीत्। तस्मिन् काले देहल्याम् औरङ्गजेबस्य शासनं प्रचलति स्म। औरङ्गजेबस्य राज्यदाहः अत्यधिकः। विना कारणम् आक्रमणं कृत्वा सः राज्यानि वशीकरोति स्म। असमराज्यमपि वशीकरणीयम् इति तस्य चिन्तनम् आसीत्। दूरदृष्टिमान् लाचितः एतत् अवगत्य गुवाहटी नगरसमीपे दुर्गनिर्माणाय आदेशं कृतवान्। औरङ्गजेबस्य आक्रमणं यदा कदाचिदपि सम्भवेत् इत्यतः अल्पे एव काले दुर्गनिर्माणं समाप्तं भवेत् इति लाचितस्य चिन्तनम्। तद्दुर्गं निर्मितं चेत् शत्रोः आक्रमणस्य निरोधः सुकरः इति सः जानाति स्म। एतत् कार्यं सः मातुलाय एव समर्पितवान्। तस्य आज्ञा आसीत् यत् दुर्गनिर्माणकार्यम् अहोरात्रं प्रचलेत् इति। अतः सैनिकाः एव निर्माणकार्ये योजिताः तेन। एकस्यां रात्रौ लाचितः दुर्गनिर्माणस्य प्रगतेः वीक्षणाय तत् स्थलं गतवान्। तस्मिन् समये सर्वे अपि निद्रामग्नाः आसन्। क्रोधसन्तप्तः लाचितः मातुलम् उत्थाप्य कठोरस्वरेण पृष्टवान्, अत्र कोऽपि कार्यरतः न दृश्यते, किमर्थम् एवम् इति। सर्वे नितरां श्रान्ताः सन्ति, अतः ते निद्रावशं गताः। मातुलः शिरः अवनमय्य एव अवदत्, किं देशे अपायग्रस्ते श्रमचिन्ता क्रियेत? भवान् किमर्थम् अत्र नियुक्तः? अविरतं कार्यं यथा प्रचलेत् तथा परिवीक्षणाय खलु? किन्तु भवता एव अत्र प्रमादः आचरितः। एषः न लघुप्रमादः, महान् देशद्रोहः एषः इति वदन् लाचितः कोशात् खड्गं निष्कास्य मातुलस्य शिरच्छेदं निर्व्यामोहं कृतवान् एव। देशहितात् अपि मातुलः श्रेष्ठः न इति तस्य चिन्तनम् आसीत्। एतत् दृष्टवन्तः सैनिकाः स्तब्धाः जाताः। निद्राहारचिन्तां परित्यज्य ते दुर्गनिर्माणकार्ये उद्यताः अभवन्। अल्पे एव काले तत् कार्यं समाप्तम् अभवत्। एतस्मात् लाचितः गतचिन्तः जातः। लाचितस्य युद्धसन्नाहं दृष्ट्वा औरङ्गजेबः महता सैन्येन सह रामसिंहनामकं सेनापतिं प्रेषितवान्। ब्रह्मपुत्रतटे शराय नामके घट्टे महत् युद्धं प्रवृत्तम्।
यदा शत्रुसेना आगता तदवसरे लाचितः आसीत् ज्वरग्रस्तः। तथापि सः ज्वरम् उपेक्ष्य रणरङ्गं प्रविश्य शौर्येण युद्धं कृत्वा शत्रुसेनां पराजितवान्। पराजयं प्राप्य रामसिंहः देहलीं प्रति प्रस्थितवान्। सः अपि आसीत् शूरः सेनानीः। सः लाचितस्य शौर्यं चातुर्यं च मुक्तकण्ठं प्रशंसितवान्। शत्रोः अपि प्रशंसां प्राप्तवान् लाचितवरफुकनः भारतदेशस्य मुकुटमणिषु अन्यतमत्वेन विराजते। धन्यः लाचितः, धन्या भारतधरणिः।